ఓం రాజాధిరాజాయ ప్రసయ్య సాహినే నమో వయం వై శ్రవణాయ కుర్మహే సమే కామాన్ కామకామాయ మహ్యం కామేశ్వరో వై శ్రవణో దధాతు కుబేరాయ వై శ్రవణాయ మహారాజాయ నమః. శతమానం భవతి శతాయుః పురుషస్యతేంద్రియ ఆయుష్యేవేంద్రియే ప్రతితిష్ఠతి. सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स्वभूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यश्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अदोऽध्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वौ यत्पुरुषः पादोऽस्येहाभवात् पुनः ततो विश्वन्यक्रामत् शासनानशने अभि तस्माद् जायत विराजो अधिपूरुषः सजातोऽस्य ऋष्यताम् पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यम् ग्रीष्म इत्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञम् तन्वानाः अबध्नन् पुरुषम् पशुम् तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः अर्चस्सामानि जिग्निरे छन्दागुंसि जिग्निरे तस्माद् यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये गेजो भयादतः गावो हजिग्निरे तस्मात् जाता अजावयः यत्पुरुषं यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरुपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् श्रीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकागुम् अकल्पयन् हमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनुयदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनागो महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अध्यः सम्भोधः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषश्च विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रजं ब्राह्मं जनयन्तः
देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ यात्तम् इष्टं मनिषाना अमुं मनिषाना सर्वं मनिषाना आशुश्रुषाणो वृषभो न युग्मो घना घनः क्षोभनश्चरुषणीनाम् सङ्क्रन्दनो निमिष एकवीरः शतगुंसेन अजयत्साकमिन्द्रः सङ्क्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुष्ट्यवनेन धृष्णुना तदिन्द्रेण जयत तत्सहध्वंयुधो नरयिषु हस्तेन वृष्णा स इषु हस्तैः सनिषङ्गिभिर्वशी सर्गस्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टजित्सोमबाहुषभ्योर्ध्वसन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीया रथेन रक्षोहामित्रागो अपबाधमानः प्रभञ्जन् सेना प्रमृणो युधा जयन्नस्माकमेध्यविधारथानाम् गोत्रभिदं गोविदं वज्रबाहुं जयन्तमज्मप्रमृणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायोऽनुसगुं रभध्वम् बलविज्ञाय सविरः सहस्वानुवादी सहमानमुग्रः अभिवीरो अभिषत्वा सहोदा जैत्रमिन्द्ररथमादिष्टगोविदो अभिगोत्राणि सहसा गाहमानोदायो वीरशतमञ्जुरिन्द्रः दुःशवनपृतनाषाढयुध्योऽस्माकं सेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं शर्ध उग्रं महामनसा